श्रद्धेयाः प्रियाः मम छात्राः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठेन आयोजितायाम् अस्याम् ई पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं सूर्यमणिरथः राष्ट्रीय संस्कृत संस्थानस्य पुरी परिसरस्य साहित्य विभागे अहं मुख्यः अध्यापकः अस्मि। तत्र भवतां कृते अधुना अस्मिन् पर्याये काव्यप्रकाशस्य पंचम उल्लासः मया पाठ्यते। काव्यप्रकाशे यथा पंचम उल्लासे पाठालोचना विहिता अस्ति तदनुगुणं भवतां समेषां सुखबोधाय मया अत्र सः पाठः आलोच्यते। जानन्ति भवन्तः काव्यप्रकाशः संस्कृत अलङ्कारशास्त्रेषु एकः मूर्धन्यः ग्रन्थः अस्ति। आचार्येण मम्मटेन असौ ग्रन्थः विरचितः। प्रायशः अलङ्कारशास्त्रे यावन्ति तत्त्वानि निहितानि सन्ति तावन्ति सर्वाणि तत्त्वानि अत्रापि उल्लिखितानि सन्ति। अतएव काव्यप्रकाशस्य कर्ता आचार्य मम्मटः वाग्देवतावतारः इति स्मर्यते। विद्वांसः अपि मुक्तकण्ठेन तस्य प्रशंसां कुर्वन्ति। अहं तु इतः परम् अधिकं किञ्चिदपि न उक्त्वा तत्र प्रकृतविषयम् अनुसरामि। भवन्तः जानन्ति काव्यप्रकाशे 10 उल्लासाः सन्ति। तेषु 10 उल्लासेषु पंचम उल्लासः अन्यतमः अस्ति। अहं तु मन्ये 10 उल्लासेषु पंचम उल्लासस्य मुख्यत्वं महत्त्वं च सर्वदा वरीवर्ति। यतः साहित्यशास्त्रे प्राणस्वरूपं यत् तत्त्वमस्ति तद्भवति व्यञ्जनातत्त्वं। व्यञ्जनातत्त्वस्य स्थापनार्थम् अयं पंचम उल्लासः सम्पूर्णतया मम्मटेन उत्सर्गीकृतः। अत्र पंचम उल्लासे सः गुणीभूतव्यङ्ग्यस्य भेदादिकं प्रदाय ततः परं व्यञ्जनायाः स्थापने महान्तं यत्नं करोति। आगच्छन्तु अधुना अस्माभिः तत्र आदितः किञ्चित् आलोचयामः। अस्माभिः ज्ञातं यत् काव्यप्रकाशे ये पाठाः सन्ति, ये पाठविभागाः अपि कल्पिताः सन्ति, तेषु पाठेषु अयं भवति अन्यतमः कश्चन पाठः। स तु आद्यः पाठः गुणीभूतव्यङ्ग्य आलोचना इति रूपेण अस्माभिः परिकल्पितः अस्ति। भवन्तः जानन्ति काव्यस्य ध्वनिः इति आनन्दवर्धनेन स्वीकृतमस्ति। स च ध्वनिः तत्र वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः इति त्रिरूपात्मकः भवति। यत्र रसस्य प्रामुख्यं वर्तते, रसः यत्र ध्वन्यते तत्र रसध्वनेः काव्यात्मत्वं स्वीकृत्य आचार्यैः बहु प्रतिपादितमस्ति। अन्ततो गत्वा ध्वन्यालोके आनन्दवर्धनः प्रतिपादयति काव्यस्य आत्मा स एवार्थः तथा चादिकवेः पुरा क्रमच द्वन्द्ववियोगोत्थः शोकः श्लोकत्वमागतः। एतेन सह प्रतिपादयति रसः एव काव्यस्य आत्मा। यद्यपि वस्तुध्वनिः वर्तते, अलङ्कारध्वनिरपि वर्तते, तथापि रसध्वनेः प्रामुख्यं तेन अङ्गीकृतम्। असौ रसध्वनिः यदा काव्यस्य आत्मरूपेण स्वीक्रियते तदानीं सहृदयानां मनसि कश्चित् नूतनः भावः उद्वेलितः भवति। सर्वे सामाजिकाः सहृदयाः रसायनितहृदयाः भवन्ति। रसं लब्ध्वा तेषां मनसि यः आनन्दो जायते सः आनन्दः अनिर्वचनीयः। अस्य रसस्य प्रामुख्ये रसध्वनिः भवति। यदा रसः गुणीभूतः भवति तदानीं रसवद अलङ्कारः भवति। स च रसवद अलङ्कारः कदाचित् गुणीभूतव्यङ्ग्ये अपि तिष्ठति। जानन्ति भवन्तः को नाम ध्वनिरिति। आनन्दवर्धनेन उक्तं यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थो व्यङ्क्तः काव्यविशेषः स ध्वनिरिति सुरिभिः कथितः। अस्य लक्षणस्य इदं तात्पर्यमस्ति यत् यत्र वाच्यार्थः वाचकशब्दश्च आत्मानं गुणीकृत्य अर्थान्तरस्य प्रतिपादकत्वं भवति तत्रैव ध्वनिर्भवति। ध्वनिस्थले वाच्यार्थः वाचकशब्दश्च सम्पूर्णतया आत्मनः उत्सर्गं कृत्वा
अर्थान्तरस्य प्रतिपादकत्वेन आत्मानं नियोजयति, अतः तत्रैव ध्वनिर्भवति। अस्य लक्षणस्य सरलतया व्याख्याने आचार्य ममटः अपि काव्यप्रकाशस्य प्रथमोल्लासे कथयति, वाच्याति सैनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमं, यत्र व्यङ्ग्यार्थः वाच्यार्थापेक्षया अतिशयः भवति, चारुत्वाधिक्येन व्यङ्ग्यार्थस्य महत्त्वं यत्र वर्तते वाच्यार्थ अपेक्षया तत्रैव ध्वनिर्भवति। अत्र इदं तात्पर्यं, यदि वाच्यार्थस्य प्राधान्यं न तिष्ठति, वाच्यार्थः व्यङ्ग्यार्थस्य कृते आत्मनः उपसर्जनं करोति, आत्मानं गुणीकरोति, तत्रैव ध्वनिर्भवति। परन्तु महाकवीनां काव्येषु एतादृशानि कानिचित् स्थलानि दृश्यन्ते यत्र वाच्यार्थस्यपि प्रामुख्यं वर्तते। तदानीं किं प्रकारकं काव्यं स्यात् इति आकाङ्क्षायां तत्रापि आचार्यैः गुणीभूतव्यङ्ग्यनामकस्य काव्यप्रकारस्य स्थितिः निरूपिता अस्ति। तेषाम् अयम् अभिप्रायः, यत्र वाच्यार्थः आत्मनः प्राधान्यं संस्थापयति, आत्मनः प्राधान्यं तावत् संरक्षति, व्यङ्ग्यार्थस्य प्राधान्यं न तिष्ठति, तत्रैव गुणीभूतव्यङ्ग्यं भवति। अत एव उक्तमस्ति, तत्र व्यङ्ग्यार्थापेक्षया वाच्यार्थस्य अप्राधान्ये गुणीभूतव्यङ्ग्यं भवति। अत एव आनन्दवर्धनेन अपि गुणीभूतव्यङ्ग्यस्य लक्षणप्रसङ्गे उक्तं, यत्र व्यङ्ग्यान्वये वाच्य चारुत्वं स्यात् प्रकर्षवत्। यदि वाच्यस्य चारुत्वं प्रकर्षवत् भवति, प्रकर्षशाली भवति, तर्हि तत्र गुणीभूतव्यङ्ग्यं भवति। अतएव आचार्यैः पुनरपि उक्तं, तत्र अतादृशी गुणीभूत व्यङ्ग्यं व्यङ्ग्ये तु मध्यमम्। अतादृशी गुणीभूत व्यङ्ग्यं व्यङ्ग्ये तु मध्यमम् इति कथनेन अतादृशी इति सप्तमी विभक्तिः, व्यङ्ग्ये अतादृशी सति, अर्थात् यथा प्रथमप्रकारे काव्यभेदे प्रथमप्रकारे काव्ये व्यङ्ग्यार्थस्य प्राधान्यमासीत्, यदि तादृशं प्राधान्यं न तिष्ठति तर्हि तत्र वाच्यार्थस्य प्रकर्षशालित्वं स्यात्, अतएव तदानीं गुणीभूतव्यङ्ग्यं भवति। अधुना गुणीभूतव्यङ्ग्यस्य आलोचनाप्रसङ्गे आचार्य ममटः काव्यप्रकाशस्य पंचम उल्लासस्य प्रारंभे गुणीभूतव्यङ्ग्यव्यवस्थाम् एव करोति। गुणीभूतव्यङ्ग्यविषये सः तत्रापि आलोचयति। ग्रन्थकारः आदौ गुणीभूतव्यङ्ग्यस्य अष्टौ प्रभेदान् दर्शयितुं लिखति। अगूढमपरस्याङ्गं वाच्यसिद्ध्यङ्गमस्फुटं संदिग्धतुल्यप्राधान्ये काक्वाक्षिप्तमसुन्दरं व्यङ्ग्यमेव गुणीभूत व्यङ्ग्यस्याष्टौ विधाः स्मृताः। अनेन क्रमेण गुणीभूतव्यङ्ग्यस्य अष्टौ भेदाः भवन्ति। आद्यः भेदः अगूढाख्यः भेदः, द्वितीयः भेदः अपरस्याङ्गभेदः, तृतीयः भेदः वाच्यसिद्ध्यङ्गभेदः, चतुर्थः अस्फुटाख्यभेदः, पंचमः संदिग्धप्राधान्यभेदः, षष्ठः तुल्यप्राधान्यभेदः, सप्तमः काक्वाक्षिप्तभेदः, अष्टमः असुन्दराख्यः भेदः इति क्रमेण अष्टौ भेदाः भवन्ति। येषु अष्टभेदेषु व्यङ्ग्यार्थस्य प्राधान्यं कदाचित् नास्ति। तत्र व्यङ्ग्यार्थस्य यत्र एकरूपेण प्राधान्यं वर्तते तत्रैव ध्वनिः, परन्तु यदि किञ्चित् तत्र प्राधान्ये न्यूनत्वं जातं, समप्राधान्यं जातम् अथवा व्यङ्ग्यार्थस्य गूढत्वं न जातं, तर्हि एवं विधेषु स्थलेषु व्यङ्ग्यार्थस्य अपकर्षः जातः, व्यङ्ग्यार्थस्य प्राधान्यं न जातम्, अतः गुणीभूतव्यङ्ग्यस्य स्थानं तत् भवितुम् अर्हति इति आचार्यस्य अभिप्रायः। अगूढशब्दस्य अर्थः अयं भवति, न गूढः अगूढः। गूढः इत्युक्ते गोपनं, यत्र व्यङ्ग्यार्थः गोपनरूपेण न तिष्ठति, अगोपनरूपेण तिष्ठति, तत्र अगूढाख्यः गुणीभूतव्यङ्ग्यभेदः जायते। कामिनी कुचकलशवत् इति आचार्यैः प्रतिपादितं। यथा काचित् कामिनी तस्याः स्तनजुगलस्य गोपनं करोति, किञ्चित् यथा झिल्लीवस्त्रद्वारेण सा स्व अंगसौष्ठवं किञ्चित् लुकायितं करोति, अन्यत्र किञ्चित् प्रकाशयति, तदानीं तस्याः अंगसौष्ठवं
द्रष्टुं सहृदयानां मनसि उत्कण्ठा जायते। परन्तु यदि व्यङ्ग्यार्थः तादृशः न भवति तर्हि तत्र अगूढाख्यः गुणीभूतव्यङ्ग्यः जातः। अतः आचार्यैः उक्तं नान्ध्रीपयोधरैवातितरां निगूढः नोगूर्जरीस्तनैवातितरां प्रकाशः अर्थो गिरामपि पिहितश्च कश्चित् सौभाग्यमेति मरहट्टवधू कुचाभः। एवं रूपेण यदि व्यङ्ग्यार्थस्य स्थितिः स्यात् तर्हि तस्य व्यङ्ग्यार्थस्य चारुत्वम् अपि स्यात्। यदि इतोपि किञ्चित् न्यूनं स्यात् तर्हि व्यङ्ग्यार्थस्य चारुत्वं नश्यति। अतएव व्यङ्ग्यार्थस्य प्राधान्यं न जायेत, ततः गुणीभूतव्यङ्ग्यं स्यात्। अतः अगूढाख्य गुणीभूतव्यङ्ग्यस्य आलोचनप्रसङ्गे ममटेन इदं पद्यम् उदाहृतं। जस्याश्रुत्कृततिरस्कृतिरेत्यतप्त शुचिव्यधाव्यतिकरेण जुनक्तिकर्णुः काञ्चीगुणग्रथनभाजनमेषसोऽस्मि जीवन्न सम्प्रति भवामि किमावहामि। विराटस्य गृहे तस्य श्यालकेन कीचकेन कृतं दुर्व्यवहारं निवेदयन्ती द्रौपदीं प्रति तत्र बृहन्नलारूपेण स्थितस्य अर्जुनस्य उक्तिरियम्। अर्जुनः कथयति यस्य मम शत्रुकृतः तिरस्कारः मम कर्णयोः प्रविश्य मां अतितरां पीडयति, अतः जीवन न भवामि, निन्दनीयजीवनोऽस्मीति अर्थः। अस्मिन् पद्ये अर्थान्तरसंक्रमितवाच्यध्वनेः अगूढत्वात् गुणीभूतावस्थां दर्शयितुं वृतौ आचार्यः ममटः लिखति यत् अत्र जीवन्नीति अर्थान्तरसंक्रमितवाच्यस्य विराटकन्यकायाः नृत्यशिक्षकत्वेन बृहन्नलारूपेण विद्यमानस्य अर्जुनस्य जीवन इति स्वगतौ जीवनाभावः इति बोधने मुख्यार्थस्य बाधा जाता, अतः लक्षणा अपि समागता। लक्षणायाः प्रयोजनरूपेण अर्जुनस्य अनुतापातिशय्यम् अत्र वर्तते। एतत् प्रयोजनं वाच्यमानं सत् अगूढं भवति। अत्र कथनस्य अयम् अभिप्रायः, यदा अर्जुनः स्वयं वदति तदानीं सः कथयति जीवन सम्प्रति किम् आवहामि। स्व उक्तौ जीवन इति यत् पदम् उक्तम् अर्जुनेन तत्र स्व उक्तौ इदं पदं बाधितं भवति। अतएव मुख्यार्थबाधेन अत्र लक्षणा आगच्छति। लक्षणया अर्थान्तरेण अर्थान्तरसंक्रमितवाच्यध्वनित्वेन अत्र मम जीवनेन किमपि प्रयोजनं नास्ति इति यत् व्यङ्ग्यम् आगच्छति तत् व्यङ्ग्यं गुप्तरूपेण स्थातुं नार्हति, अतएव सहसा वाच्यमानं भवति। अतः इदमेव अगूढाख्यं गुणीभूतव्यङ्ग्यस्थलम्। पुनः लक्षणमूलस्य अत्यन्ततिरस्कृतवाच्यध्वनौ अगूढाख्यगुणीभूतव्यङ्ग्यस्य भेदं दर्शयितुम् आचार्यः ममटः लिखति उनिद्रकोकनदरेणुपि संगीताङ्गः गायन्ति मञ्जुमधुपा गृहदीर्घिकासु एतत् चकास्ति चरवेर्नवबन्धुजीव पुष्पच्छदाभमुदयाचलचुम्बिबिम्बम्। अत्र आचार्यस्य अयम् अभिप्रायः उदयाचलचुम्बिबिम्बम् इति सूर्यस्य यत् बिम्बम् अत्र प्रतिपादितमस्ति तत् बिम्बम् उदयाचलचुम्बी भवति। अत्र रात्रौ रतिक्लान्ता काचित् नायिका प्रगाढनिद्रया सहिता अस्ति। तां निद्रितां नायिकां प्रातः प्रबोधयितुं तस्याः सखी आगत्य कथयति, अरे सखी, एतावत् कालं यावत् त्वया सुप्तम्, अधुना प्रातः कालः समागतः, कथं निद्रा त्वया न त्यज्यते। एतत् प्रकाशयितुं सा कथयति रवेः बिम्बम् उदयाचलचुम्बी जातम्। अत्र उदयाचलचुम्बी जातम् इति कथनेन अत्यन्त तिरस्कृतवाच्यध्वनिर्भवति। कथमिति चेत् चुम्बी चुम्बनं तु सजीवस्यैव कार्यं। यः कश्चित् सजीवः अस्ति सः अपरस्य सजीवस्य कृते अथवा निर्जीवस्य कृते चुम्बनं कर्तुं शक्नोति, परन्तु निर्जीवं रविबिम्बं कथम्
उदयाचलस्य चुम्बने समर्थं भवति। अत्र आचार्यः कथयति उदयाचलचुम्बी बिम्बं रवेः चकास्ति इति नैकायाः सखी यत् उक्तवती। अत्र चुम्बनं तावत् सजीवस्य धर्मः भवति। कश्चित् सजीवः अपरस्य कस्यचित् कृते चुम्बनं दातुं शक्नोति। निर्जीवं रविबिम्बं कथम् उदयाचलस्य चुम्बने समर्थम् इति अत्र मुख्यार्थस्य बाधा जाता। यतः रविबिम्बं निर्जीवं तस्य चैतन्यं नास्ति, तस्य बिम्बस्य जीवनमपि नास्ति, अतः सः उदयाचलस्य चुम्बने असमर्थत्वं भवति। रविबिम्बं निर्जीवं भवति, अतएव निर्जीवस्य रविबिम्बस्य निर्जीवस्य सूर्यस्य बिम्बस्य करस्य किरणस्पर्शस्य उदयाचलचुम्बने किमपि सामर्थ्यं नास्ति। अतएव अत्र मुख्यार्थस्य बाधा जाता। अतएव एतेन तत्र व्यङ्ग्यार्थस्य वाच्यमानत्वं जातं, येन अयं व्यङ्ग्यार्थः स्वप्राधान्यं गूढरूपेण स्थापयितुं न शक्नोति। अतएव अगोपनत्वं जातं, सामान्यरूपेण वाच्यमानं जातम्। अत्र अयमेव आचार्यस्य अभिप्रायः। पुनः अभिधामूलध्वनेः तत्र कथम् अगूढत्वम् अस्ति एतदपि दिदर्शयिष्युः आचार्यः अन्यत् एकं पद्यम् उदाहरति। अत्रासिति फणिपाशबन्धनविधिः शक्त्या भवद्देवरे गाढं वक्षसि ताडिते हनुमता द्रोणाद्रिरत्राहृतः दिव्यैरिन्दजिदत्र लक्ष्मणसरैः लोकान्तरं प्रापितः केनाप्यत्र मृगाखिराख्यसपतेः कृत्ता च कण्ठाटवी। अस्मिन् पद्ये अन्तिमचरणे केनाप्यत्र इति स्थले अभिधामूलान्तर्गत अर्थशक्तिमूलानुरणनरूपव्यङ्ग्यस्य अगूढत्वं वर्तते। अत्र इदं तात्पर्यं यदा लङ्कानगर्यां रावणं विनाश्य रामचन्द्रः पुष्पकजानमारुह्य अयोध्यां प्रति आगच्छति, तदानीं मध्ये मार्गम् आकाशे स्थित्वा सः स्वप्रियां सीताम् उद्दिश्य रणस्थल्याः विभिन्नानि स्थानानि दर्शयति। तत्र रणस्थलीमध्ये कुत्रचित् इन्द्रजितः वधः आसीत्। इन्द्रजितः इत्युक्ते इन्द्रजित् नाम्नः राक्षसस्य वधः कृतः आसीत्। कुत्रचित् अन्यत् किमपि राक्षसाणां वधादिकर्म कृतमासीत्, तत्सर्वं सः प्रदर्शयति। अन्तिमे सः कथयति, हे सुमुखी, अत्रापि भवती पश्यतु, अत्र केनापि तस्य रावणस्य कण्ठाटवी कृत्ता। कृत्ता इत्युक्ते खण्डिता। कण्ठाटवी इत्युक्ते दशग्रीवत्वात् तस्य 10 शिरांसि सन्ति। 10 शिरसां छेदनं केनचित् कृतम् इति रामेण अत्र उच्यते। अत्र अन्तिमे पादे केनापि कृत्ता इति यदुक्तं तत् केनापि इति पदप्रयोगात् रामेण इति अर्थः झटिति एव आगच्छति। अतएव तत्रापि इति पदे तत्र केनापि इति स्थाने तत्रापि इति पदस्य योजने रामपदस्य अर्थः तत्र व्यङ्ग्यरूपेण आगच्छति। रामः इति व्यङ्ग्यरूपेण यदि आगतः स्यात् तर्हि अत्र व्यङ्ग्यार्थस्य प्राधान्यं स्यात्, परन्तु व्यङ्ग्यार्थस्य प्राधान्यम् अत्र न वर्तते इति कृत्वा अत्र गुणीभूतव्यङ्ग्यस्य स्थलमिति आचार्यस्य अभिप्रायः। गुणीभूतव्यङ्ग्यस्य द्वितीयः भेदः तत्र आचार्येण प्रदर्श्यते अपरस्याङ्गम् इति। अपरस्य अङ्गम् इति कथनेन यदि कश्चित् रसः अपरस्य रसस्य अङ्गत्वेन परिणतः भवति, यदि कश्चित् रसः अपरस्य भावस्य वा अङ्गरूपेण परिणतः भवति, एतादृशेषु स्थलेषु अपि अपरस्य अङ्गत्वं जायते। अपरस्य अङ्गत्वेन यदा अर्थः व्यङ्ग्यः तिष्ठति तदानीं तस्य स्वप्राधान्यं नश्यति। अतएव तादृशे स्थले अपि गुणीभूतव्यङ्ग्यं भवति। तद् गुणीभूतव्यङ्ग्यं भवति अपराङ्गम्। तत्र अपराङ्गगुणीभूतव्यङ्ग्यस्य उदाहरणप्रदर्शने आचार्यः लिखति, अयं सरसनोत्कर्षी पीनस्तनविवर्धनः नाभ्यूरुजघनस्पर्शी निविविस्रंसनः करः। अत्र महाभारतयुद्धे भूरिश्रवः इति कौरवपक्षीयः कश्चित् सेनापतिः मारितः। भूरिश्रवस्य मरणवार्तामाकर्ण्य तस्य पत्न्यः युद्धस्थलीमागत्य पश्यन्ति, तस्य भूरिश्रवसः छिन्नः करः तत्र पतितः। तं छिन्नं करम् आलोक्य पत्न्यः विलपन्ति। अयं सः करः, यः करः रसनोत्कर्षी आसीत्। शृङ्गारसमये यः करः अस्माकं
रसनाम् उत्कर्षितवान्, अस्माकं रसनायाः उन्मोचनं कृतवान्। अयं सरसनोत्कर्षी। पुनः अयं स एव करः यः पीनस्तनविमर्दनः। अस्माकं यत् पीनस्तनजुगलम् अस्ति तत् पीनस्तनजुगलम् अनेन करेण अपि मर्दितमासीत्। अयं स एव करः यः करः अस्माकं पीनस्तनमर्दनकारी आसीत्। अस्माकं यत् पीनं पृथुलकुचजुगलं वर्तते तस्य कुचजुगलस्य मर्दनकारी आसीत् अयमेव छिन्नः करः। न केवलं एतत्, नाभि उरुजघनस्पर्शी अपि अयं करः आसीत्। शृङ्गारक्रीडायाम् अयं करः अस्माकं नाभिप्रदेशस्य स्पर्शं कृतवान्, उरुप्रदेशस्य स्पर्शं कृतवान्, पुनः नाभि उरुजघनस्थलस्य अपि स्पर्शनं कृतवान्। अतः एतादृशः अयं सः करः अस्ति। अत्र कथनस्य अयम् अभिप्रायः प्राकरणिकदृष्ट्या स्वामिनः मरणात् करुणरसः अत्र प्रधानतया वर्तते, परन्तु यया शैल्या अस्य वर्णनं कृतमस्ति तत्र शृङ्गारस्य अपि ज्ञानं जायते। अत एव शृङ्गाररसस्य अपि अत्र मुख्यतया स्वामिनः मरणात्, अत्र भूरिश्रवसः स्वामिनः मरणात् करुणरसः मुख्यः अस्ति, परन्तु यादृश्या शैल्या अत्र करुणस्य वर्णनं कृतमस्ति सा शैली शृङ्गाररसस्य अपि स्मारिका भवति। नाभिरुजघनस्पर्शी निविविस्रंसनः करः पृथुलस्तनमर्दनकारी अयं करः इति कथनेन अत्र शृङ्गारस्य अपि अनुभवो जायते, परन्तु प्राकरणिकदृष्ट्या अत्र करुणस्य प्रामुख्यमस्ति, शृङ्गारस्य गौणत्वमस्ति। अत्र अपराङ्गमिति उक्ते यदि कश्चित् रसः अपरस्य रसस्य भावस्य वा अङ्गरूपेण तिष्ठति तर्हि तत्र रसः स्वप्राधान्यं जहाति, तत्र व्यङ्ग्यरूपेण सः स्थातुं नार्हति। अत एव अपरस्य अङ्गरूपेण विद्यमानत्वात् इदं स्थलम् अपराङ्गगुणीभूतव्यङ्ग्यस्य स्थलं भवितुम् अर्हति इति आचार्यस्य अभिप्रायः। पुनः रसस्य भावाङ्गतया अपराङ्गगुणीभूतव्यङ्ग्यस्य स्थलं दिदर्शयिषुः आचार्य ममटः काव्यप्रकाशस्य पंचमोल्लासे अन्यतेकं पद्यम् उदाहरति। कैलासालयभाललोचनदृशा निर्वर्तिता लक्तक व्यक्तिः पादनखद्युतिर्गिरिभुवः सावः सदात्रायताम्। स्पर्धा बन्धसमृद्ध एव सुदृढं रूढा ययोर्नेत्रयोः कान्तिः कोकनदानुकार सरसा सद्यः समुच्छार्यते। अस्मिन् श्लोके कवेः पार्वती विषयिणी रतिर्वर्तते। अत्र पार्वती देवी भवति। साहित्यिकानां मतेन देवादिविषया रतिर्भावः। अत्र पार्वती विषयिणी रतिः अत्र विद्यमानत्वात् अत्र कविविषयिणी पार्वती रतिः अत्र भावत्वेन वर्तते, परन्तु अस्य रतिभावस्य अङ्गरूपेण पार्वतीं प्रति शिवस्य शृङ्गारभावोऽपि वर्तते। अतएव भावाङ्गतया रसस्य शृङ्गारस्य विद्यमानत्वात् इदं स्थलं भवति गुणीभूतव्यङ्ग्यस्य स्थलम्। अपराङ्गगुणीभूतव्यङ्ग्यस्य स्थलरूपेण इदं पद्यम् अपि ममटेन संगृहीतम् उदाहृतं च। पुनः भावस्य अङ्गरूपेण विद्यमानस्य अपरस्य भावस्य अङ्गत्वमाश्रित्य जायमानं गुणीभूतव्यङ्ग्यस्थलं ममटः दर्शयति। अत्युच्चः परितस्फुरन्ति गिरयः स्फारास्तथाम्भोधयः स्थानेतानपि बिभ्रति किमपि न क्लान्तासि तुभ्यं नमः। आश्चर्येण मुहुर्मुहुस्तुतिमिति प्रस्तौमि यावत् भुवः तावत् बिभ्रदिमं स्मृतस्तव भुजो वाचस्ततो मुद्रितः। अस्मिन् पद्ये कश्चित् चाटुकारः राज्ञः स्तुतिं करोति। सः कथयति राज्ञः पुरस्तात्, भो राजन्, इयं पृथिवी अति विशाला अस्ति। अत्र अत्युच्चाः पर्वताः अपि शोभन्ते, बहवः समुद्राः, बहुयः नद्यः अपि अत्र विराजन्ते। एतान् सर्वान् बिभ्रति पृथिवी सुस्थिरा वर्तते। अतएव अहं चिन्तयामि पृथिवी सर्वेभ्यः अपि महत्तरी। यदा एतद् विचिन्त्य अहं पृथिव्याः स्तुतिं कर्तुम् आरेभे तदानीं भवतः भुजः मम स्मृतिपथम् आगतः।
मया चिंतितं मया स्मृतं अरे अहं कथं पृथिव्याः स्तुतिं कर्तुं गच्छामि। अस्याः पृथिव्याः अपि धारणं राज्ञः भुजेन कृतमस्ति। अतएव पृथिवी अपेक्षया भुजस्य बलियस्त्वम् अत्र प्रतिपादितम्। अतएव अत्र कविविषयिणी पृथिवीरतिः भावत्वेन वर्तते। ततः यदा राज्ञः अपि स्तुति प्रसंगे पृथिव्याः नीचत्वं प्रदर्शितम्, अर्थात पृथिवी यदि एतान् सर्वान् बिभ्रति बलियसी अस्ति, तथापि एतस्याः बलियस्याः पृथिव्याः धारणं राज्ञा कृतम् इति कृत्वा पृथिवी अपेक्षया राज्ञः महत्तरं प्रतिपादितम् अस्ति। अतएव कवेः राजविषयकः रतिभावः अपि अत्र भावरूपेण वर्तते। उक्तमस्ति तत्र मुनिविषयिणी रतिः, राजविषयिणी रतिः, देवविषयिणी रतिः, पुत्रविषयिणी रतिर्वा यत्र वर्तते तत्र भावः स्यात्। देवादिविषया रतिः भावः प्रोक्तः, व्यभिचारी तथा अंजितः। अतएव भावस्य इदं यत् लक्षणं वर्तते तदनुसारेण अत्र आदौ पृथिवी विषयिणी रतिः वर्तते, ततः राजविषयिणी रतिर्वर्तते। पृथिवी विषयिणी रतिभावस्य अंगरूपेण राजविषयकरतिभावस्य स्थितित्वात् अत्र भावस्य अंगरूपेण भावस्य विद्यमानत्वं वर्तते। अतएव अपरांग गुणीभूत व्यंग्यस्य स्थलमेतदिति आचार्यमठस्य अभिप्रायः। अनन्तरं रसाभास भावाभासयोः भावांगत्वेन स्थितयोः अपरांग गुणीभूत व्यंग्यस्य स्थलम् उदाहर्तुम् आचार्यमठः अन्यत् पद्यम् उपस्थापयति। तज्जथा बन्दीकृत्य नृपद्विषां मृगदृशा स्ताः पश्यतां प्रेयसां श्लिष्यन्ति प्रणमन्ति लान्ति परितः चुम्बन्ति ते सैनिकाः अस्माकं सुकृतैर्दृशोर्निपतितो शौचित्यवारङ्निधे विध्वस्ता विपदो खिलास्तदिति तैः प्रत्यर्थिभिः स्तूयसे। अत्र चाटुकारः राज्ञः चाटुकरण प्रसंगे कथयति, हे राजन्, भवतः सैनिकाः शत्रून् पराजित्य तेषां सम्मुखे तेषां पत्नीः आलिङ्गन्ति, चुम्बन्ति, मानभङ्गाय प्रणमन्ति, पत्नीनाम् अङ्गानि अपि श्लिष्यन्ति। लज्जाजनक परिस्थितिमेताम् अवलोक्य अपि ते शत्रवः कुपिताः न भवन्ति, प्रत्युत भवतः प्रशंसां कुर्वन्ति। ते कथयन्ति, हे महाराज, अस्माकं भाग्यवशतः भवान् अस्माभिः अवलोकितः, अस्माकं सर्वाः विपदः अधुना विनष्टाः जाताः। अत्र कथं रसाभासो वर्तते, भावाभासो वा वर्तते तत् प्रतिपादयति आचार्यः ममटः। तत्र अनौचित्य रतिः रसाभासः इति साहित्यिकाः वदन्ति। यत्र रतिः अनुचिता भवति तत्र रसाभासो जायते। राज्ञः सैनिकाः राजपत्नीनां कृते शत्रुराजस्य पत्नीनां कृते यादृशम् आचरणं कुर्वन्ति तत् आचरणं शृङ्गाररसस्य आभासत्वं सूचयति। तत्र शत्रुराजस्य पत्नीनां कृते सैनिकैः यः व्यवहारः कृतः सः उचितः रतिमूलकः न भवति। अतएव अनुचित्यात् अत्र रसाभासो जातः। यतः राज्ञः पत्नी तादृशी महती भवति, तादृश्याः महत्याः राजपत्न्याः कृते तादृशस्य महत्शालिनः राज्ञः अपि स्थानम् अपेक्षते। परन्तु राज्ञः स्थाने सैनिकानां स्थानं परिकल्पितमस्ति। अतएव रतिः अनुचिता जाता। अनुचित रतियोगेन अत्र रसाभासो जातः। तत्र रसाभासस्य अंगरूपेण अपि भावाभासो वर्तते। तत्र अनुचितः भावः भावाभासः इति उच्यते। शत्रवः राज्ञः स्तुतिं कुर्वन्ति, तत्र राज्ञः पुरस्तात् अथवा शत्रुराजा तत्र वर्तते, शत्रुराजस्य पुरस्तात् तत्र शत्रूणां पत्नीनां कृते या अवस्था वर्तते तत्र शत्रवः कुपिताः भवेयुः, परन्तु शत्रवः कुपिताः न भवन्ति, प्रत्युत राज्ञः स्तुतिं कुर्वन्ति। हे राजन्, भवतः सैनिकाः यद्यपि अस्माकं पत्नीषु
एवं अपि आचरन्ति तथापि वयं चिन्तयामः अस्माकं सर्वाः विपदः विनष्टः जातः इति। अतएव अत्र शत्रूणां राज्ञः कृते यादृशः व्यवहारः भवति सः व्यवहारः अपि अनुचितः। शत्रुत्वात् सैनिकानां शत्रुत्वात् अन्येषां शत्रुराजानां तत्र व्यवहारः कठिनः भवेत्। ते कुपिताः सन्तः राज्ञः कृते गालिं दद्युः, परन्तु तादृशीम् अवस्था अत्र न भवति। प्रत्युत शत्रवः राज्ञः कृते स्तुतिं कुर्वन्ति, अतः अत्र अनुचितः भावः जातः, तेन भावाभासः जातः। एतयोः सकाशात् अत्र गुणीभूतव्यङ्ग्यं जातम्। अतः आचार्यः कथयति अपरांग गुणीभूतव्यङ्ग्यरूपेण इदं स्थलमपि वर्तते। अत्र रसाभासस्य अंगरूपेण भावाभासस्य स्थितिः अपि वर्तते। अतः इदं स्थलं भवति अपरांग गुणीभूतव्यङ्ग्यस्य स्थलम् इति। इदानीं यावत् अस्माभिः गुणीभूतव्यङ्ग्यस्य यः भेदविषयः आलोचितः तत्र इतराङ्गत्वेन अपरस्य अंगत्वेन अगूढत्वेन तत्र अनेके विषयाः अस्माभिः आलोचिताः सन्ति। तत्र व्यङ्ग्यस्य प्राधान्ये ध्वनिः यत्र न भवति, वाच्यार्थस्य यत्र प्राधान्यं वर्तते तत्रैव गुणीभूतव्यङ्ग्यं भवति। गुणीभूतं व्यङ्ग्यम् इति कथनेन स्वतः ज्ञायते अगुणीभूतं गुणीभूतं यथा भवति इति गुणीभूतव्यङ्ग्यं भवति। अभूत तद्भावे चुयिः इति एकः प्रत्ययः अत्र लग्नः वर्तते। अभूत तद्भावे चुयिः इति प्रत्यययोगेन गुणीभूत शब्दस्य निष्पत्तिर्भवति। अर्थात् यत्र व्यङ्ग्यस्य प्राधान्यं तत्र ध्वनिः, यत्र व्यङ्ग्यस्य अप्राधान्यं गुणीभूतत्वं तत्र गुणीभूतव्यङ्ग्यम् इति मुख्यतया अस्माभिः ज्ञायते। तत्र गुणीभूतव्यङ्ग्यस्य भेदाकलन प्रसंगे आचार्यः मम्मटः पंचम उल्लासस्य प्रारंभे अष्टौ भेदान् प्रदर्शयति। तेषु अष्टभेदेषु केचन भेदाः अत्र अस्माभिः आलोचिताः। इतः परं गुणीभूतव्यङ्ग्यस्य अन्येपि भेदाः अस्माभिः आलोचयिष्यन्ते। तत्र पुङ्खानुपुङ्खरूपेण यदा सर्वेपि गुणीभूतव्यङ्ग्यस्य भेदाः अस्माकं दृक्पथम् आगमिष्यन्ति तदानीं भो छात्रा भवताम् एकः निर्मलः ज्ञानविशेषः उदेष्यति। भवन्तः गुणीभूतव्यङ्ग्यविषये सम्पूर्णरूपेण सम्पूर्णं तथ्यमपि ज्ञातुं प्रभविष्यन्ति। अतः अधुना अस्मिन्नेव पर्याये एतावत् पर्यन्तम् उक्त्वा गुणीभूतव्यङ्ग्यस्य प्रथमभागः अस्माभिः समाप्यते। इतः परं गुणीभूतव्यङ्ग्यस्य अन्ये ये भेदाः सन्ति तद्विषये मम्मटेन कथम् आलोचितं सः आलोचनाभागः द्वितीयपाठे द्वितीयपाठ्यांशे अस्माभिः पुनः अपि आलोचयिष्यते। तावत् शुभमस्तु। ओम श्रीः।